गदासित्काल् तिन्धी तडविपि न सङ्गीतपगरो मुता गोपीनारी वदनकमलास्वादमतुपह रमा शम्बुब्रह्मा मरपदि गणेशार्जितपदो जगन्नाथः स्वामी नयनपदकामी भवतु मे भुजे स्वये शिरसि शिखि कटितडे सुकूलं नेत्रान्ते सहसर कटाक्षं वितदे सदा श्रीमद्बृन्दा वन वसितलीलापरिचयो जगन्नाथः स्वामी नयनपदकामी भवतु मे महाम्बोधे स्थिरे कनकरुसिरे नीलशिखरे वसन्प्रासादान्त सहजपलपत्रेण बलिना सुपत्रामत्यस्त सकलसुर सेवावसुरधो जगन्नाथः स्वामी नयनपदकामी भवतु मे गदा पारा वारा सौम सुरदमलपद्मोद्पवङ्कैः सुरेन्द्रैराराध्यः श्रुतिगणसिकागीतसरितो जगन्नाथः स्वामी नयनपदकामी भवतु मे रतारूढो मेळितङ्गतपूते वडबलैः स्तुतिप्रादुर्भावं प्रतिपद मुपाकर्ण्यसदयः दया सिन्धुर्भानो सकलजगता सिन्धुसुदया जगन्नाथः स्वामी नयनपदकामी भवतु मे परब्रह्मपीठः कुवालयतल्दोत्पुल्लनयनो निवासीनीलत्रौ निहितसरनो नन्दशिरसि रसानन्दो राधा सरसव बुरालिङ्गनसुगो जगन्नाथः स्वामी नयनपदकामी भवतु मे न वै प्रात्यं राज्यं न च कनकिदां भोगविभवं न यासेऽहं रम्यां निखिलजगन् ्यां वरवधूं सता काले काले प्रथमपदिना सीतचरितो जगन्नाथ स्वामी नयनपदकामी भवतु मे हरध्वं संसारं धृतर मसारं सुरपदे हरध्वं पापानां विदति मभारं यादवपते अहो दीनानाथं निहितमसलं निश्चितपदं जगन्नाथः स्वामी नयनपदकामी भवतु मे इति जगन्नाथाष्टकम्